सर्वेषां उगादि शुभाशयाः। ओम श्रियमेव वरुन्धे शीते वाते पुनर्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेव वरुन्धे पश्यति पुत्रं पश्यति पौत्रम् प्रप्रजया पशुभिर्मिथुने ध्यायते यस्यैवं विदुषोऽग्निहोत्रं जिह्वति यवचैन देवं वेद। ॐ संवत्सरमेतत्पतञ्जलेषु द्वौ वामासौ नियमः समासेन तस्मिन् नियमविशेषाः त्रिश्रवणमदकोपस्पर्शी चतुर्धकालपानभक्तः स्यात् अहरहर्वा भैक्षमस्नीयात् औदम्भरेभिः समिद्भिरग्निम् परिचरेत् पुनर्मामैत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यम् कुर्वीत अधन्दयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः पृथिभ्यः संवत्सराय वरुणायारुणायेतुर्वृतहोमाः प्रवर्ग्यपदादेशः करुणाकाण्डर्षयः अरण्ये धेयेरण्य भद्रम् कर्णेभिर्दिग्देति पित्वा महानाम्नेभिर्दकोशग्रस्पर्श समाचार्यो दद्यात् शिवानः सन्तमेत्योषधीरा लभते सुमृढीकेति भूमिम् एवमुपवर्गे धेनुर्दक्षिणा कृतम् सम्भासश्चक्षौमम् अन्यत्वा शुक्लम् यथाशक्तिवा देवज्ञस्वाध्यायधर्मेण अरण्ये धेयीत तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्जिदत्राः स्त्रीरङ्गैस्तुष्ट्वागम् सस्तनाभिः यसेम देवहितम् यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 शतमानम् भवति शतायुः पुरुषस्त्रेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति।